हरे ओम मूर्तित्वे परिकल्पितः सशभृतो वर्त्मा पुनर्जन्मनाम् आत्मेत्यात्मविदां क्रतुस्येजतां भरतामरज्योतिषाम् लोकानां प्रलयोद्भवस्थितिर्भुः स्यानेकधाय सुतो वाचं नः सददात्मनेककिरण त्रैलोक्यदीपो रविः। अद्य नवमपाठ विषये भवतां सर्वेषां स्वागतम्। अद्य विषयः वर्तते ज्योतिषगणितम्। परिचयः भटोत्पलः श्रीपतिश्च। उद्देश्यम् अस्ति यत् भटोत्पलस्य परिचयज्ञाने छात्राः जनाः दक्षाः भविष्यन्ति। श्रीपतेः परिचयज्ञाने कुशलाः भविष्यन्ति। भटोत्पलस्य कृतीनां श्रीपतेः कृतीनाम् आगमने निपुणः भविष्यन्ति। ग्रन्थानां वर्णविषयस्य गभीरावबोधे नैपुण्यम् आगमिष्यन्ति। परिचयः प्रथमं तावत् भटोत्पलस्य। भटोत्पलः कः आसीत्? भटोत्पलः आचार्यः अस्ति। भटोत्पलः ज्योतिषजगति त्रिषु स्कन्धेषु प्रावीण्यं विभरति। सः ज्योतिषशास्त्रे एकाकी एव आचार्योऽस्ति। यः प्राचीनग्रन्थैः सह सम्बद्धोऽस्ति। भटोत्पलः स्वकीयटीकासु वैदिकसंहिताग्रन्थान् संहिताकारांश्च समुद्धरति। तेषामुल्लेखं करोति। अस्य अनेके टीकाग्रन्थाः मूलग्रन्थाश्च प्रसिद्धाः सन्ति। असौ बृहज्जातकटीकावसाने स्वस्थितिकालस्य उल्लेखम् एवं करोति। चैत्रमासस्य पञ्चमासस्य पञ्चम्यां स्थितायां गुरुवासरे बस्वषष्ठाष्टमिति शाके कृतेयं विवृतिर्मया। अर्थात् चैत्रमासे शुक्लपक्षे पञ्चम्यां तिथौ बृहस्पतिवासरे अष्ट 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 शकाब्दे भटोत्पलः बृहज्जातकग्रन्थस्य टीकां कृतवान्। एवं सः बृहत्संहिताग्रन्थस्य टीकायां लिखति, फाल्गुनस्य द्वितीयायां हसितायां गुरोर्दिने बस्वष्टाष्टमिति शाके कृतेयं विवृतिर्मया। तात्पर्यम् अस्ति, फाल्गुनमासस्य कृष्णपक्षे द्वितीयातिथौ बृहस्पतिवासरे अष्ट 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 शकाब्दे इयं टीका भट्टोत्पलेन कृता। भट्टोत्पलस्य बहवः टीकाग्रन्थाः मौलिकग्रन्थाश्च सन्ति। श्रीपतिः अपरः आचार्यः श्रीपतिः श्रीपतिः आचार्योऽयं त्रिस्कन्धज्योतिषे निष्णातोऽस्ति। अस्य स्मरणम् आर्यभट्टवराहमिहिरलल्लब्रह्मगुप्तैः सह भवति। सः सिद्धान्तपक्षीयान् ग्रन्थान् पुराग्रन्थान् च लिखितवान्। अस्य पितुः नाम नागदेवः, पितामहस्य चाभिधानं केशवभट्टः इति रत्नमालाग्रन्थस्य टीकायां प्राप्यते। श्रीपतिः काशीनिवासी आसीत् इत्यपि ज्ञायते। भास्कराचार्यः मुनीश्वरश्च अस्य स्मरणं कुरुतः स्म। अस्य स्थितिकालः नव षट् एकं शकाब्दम् अस्ति। अनेन जाक्
अखंड साधनं विहाय चाप माध्यमेन ज्ञा साधनं निर्दिष्टं उक्तं च दो कोटि भाग रहिता विहता खनाग चंद्रास्तदीय चरणों नसरार्क दिग्भिः ते व्यासखंड गुणिता विहता फलं तु जाभिर विनापि भवतो भुज कोटि धंदा भटोत्पलस्य कृतयः भटोत्पलः विविध ज्योतिष ग्रंथानां टीकाः कृतवान् विविधान च मौलिक ग्रंथान प्रणीतवान् तस्य टीका ग्रंथाः एवं सन्ति। प्रथमं बृहज्जातकस्य टीका, द्वितीयं लघुजातकस्य टीका, तृतीयः षड्पञ्चाशिका टीका, चतुर्थः बृहन्मानस्टीका, पुनश्च बृहत् संहिता टीका, पुनः खंडखाद्य टीका, योग यात्रा वराहमिहिरस्य कृतिः वर्तते तस्यापि टीका कृता। भटोत्पलस्य मौलिकाः ग्रन्थाः सन्ति प्रश्नज्ञानं, राहु नामकरणं, करण ग्रन्थाः, पुनश्च श्रुस्वः शकुन शास्त्रं, पुनः रमलसारः, श्रीपतेः रचना, आचार्य श्रीपतेः सर्वाधिकख्याताः ग्रन्थाः एवं सन्ति। ग्रन्थाः सिद्धान्तशेखराः, धीकोटि विद्युत्करणं, रत्नमाला, पुनश्च जातकपद्धतिः, पुनश्च पाटीगणितं, पुनश्च बीजगणितम्, अपरः रमलपद्धतिः। श्री बिहारीलाल शर्मवशिष्ठमहोदयः ज्योतिषरत्नमालाग्रन्थस्य सम्पादनं कृतवान्। सः ग्रन्थस्य भूमिकायां पञ्चदशग्रन्थानाम् उल्लेखं करोति। सर्वे ग्रन्थाः अधुना न प्राप्यते, किन्तु तेषामुद्धरणम् उल्लेखस्य ग्रन्थेषु दृश्यते। श्रीपतेः वचनानां समादरः न केवलं ज्योतिषक्षेत्रे अपि तु धर्मशास्त्रेऽपि वर्तते। धर्मसिन्धु निर्णयसिन्धुप्रभृतिग्रन्थेषु श्रीपतिमतम् उल्लिखितं वर्तते। श्रीपतेः पञ्चदशग्रन्थानाम् अविधानानि एवं सन्ति: पाटीगणितं, बीजगणितं, सिद्धान्तशेखरः, उन्नतनं, धीकोटिकरणं, ज्योतिषरत्नमाला, ज्योतिरत्नसारः, ज्योतिषरत्नावली, श्रीपतिनिबन्धः, श्रीपति व्यवहारनिर्णयः, श्रीपतिः संहिता, श्रीपतिः समुच्चयः, श्रीपतिः व्यवहारनिबन्धः, श्रीपतिः पद्धतिः, पुनश्च श्रीपतिः ग्रन्थसर्वस्वम्। इत्थं कालिकाता विश्वविद्यालयस्य विश्रुत ज्योतिर्विदः बबुआ मिश्र महाभागः सिद्धान्तशेखर ग्रन्थस्य सम्पादनं कृतवान्। ग्रन्थस्य भूमिकायां सः अष्टनवावशिष्टानां ग्रन्थानाम् उल्लेखं कृतवान्। ते ग्रन्थाः एवं सन्ति: ग्रन्थाः जातकपद्धतिः, श्रीपतिः, श्रीपतिपद्धति वा, ज्योतिषरत्नमाला, श्रीपतिरत्नमाला वा, रत्नसारः, श्रीपतिनिबन्धः, श्रीपतिसमुच्चयः, धीकोटिदं करणं,
भ्रु मान करणम सिद्धांत शेखर। सिद्धांत शेखर ग्रंथे ग्रहगणिताध्याय द्वादश अध्यायाः सन्ति, तस्य ग्रंथस्य अध्यायाः एवं सन्ति। ग्रह भगण भगणाध्यायः, मध्यमाध्यायः, अस्पष्टाध्यायः, त्रिप्रश्नाध्यायः, चंद्रग्रहणाध्यायः, सूर्यग्रहणाध्यायः, पर्व संभवाध्यायः, पाताध्यायः, उदयास्तध्यायः, चंद्राध्यायः, ग्रह युद्धाध्यायः, भग्रहे भग्रह योगाध्यायस्य। श्रीपते कतिपय ग्रंथानां संक्षेपेण वर्ण विषयाः इत्थं प्रकाराः सन्ति, इत्थं सन्ति। रत्नसारः श्रीपतिना रचितः ग्रंथोऽयं मिथिलाक्षेत्रे अतीव ख्यातिर्लब्धोऽस्ति। ग्रंथेऽस्मिन् विवाहोपनयन प्रभृतिसंस्काराणां विवेचनं बोधगम्यरीत्या श्रीपतिः कृतवान्। श्रीपतिनिबन्धः ग्रंथेऽस्मिन् श्रीपतिः संहिता होरा मुहूर्तविषयकान् निबन्धान् निबद्धवान्। ग्रंथोऽयं प्राचीनविषयेषु प्रामाणिकं तथ्यं प्रस्तौति। सुधाकर महामहोपाध्याय महोदयः व्यवहाररत्नावली संगीते स्वकीये ग्रंथे श्रीपतिनिबन्धस्योल्लेखं करोति। श्रीपत्यादिनिबन्धेभ्यः किञ्चिदाकृष्य लिख्यते शिशूनां व्यवहाराय, सन्तः कुर्वन्तु सम्मतिं सम्मतिम्। अर्थात् ग्रंथस्य रचयिता श्रीपतिनिबन्धतः किञ्चित् तथ्यानि आदाय ग्रंथोऽयं लिखति। तस्य ग्रंथस्य प्रयोजनं शिशूनां बालानां बालमतीनां जनानां प्रयोगार्थं वर्तते। विद्वज्जनानां सम्मतिः अत्र अपेक्षते। जातकपद्धतिः, जातकपद्धतिग्रन्थस्य अपरं नाम जातककर्मपद्धतिः श्रीपतिपद्धतिर्वा वर्तते। अत्र जातकस्य जन्मपत्रिकानिर्माणपद्धतिः वर्णिता अस्ति। ग्रन्थेऽस्मिन् तन्वादिभावानां प्रतिपादनं श्रीपतिः स्वकीयरीत्या कृतवान्। अस्य ग्रन्थस्य अध्यायाः पञ्च सन्ति, ते एव भावाध्यायः, दृष्टिबलाध्यायः, बलाध्यायः, इष्टकाध्यायः, आयुर्दायाध्यायश्च। एतेषु अध्यायेषु दिवागतनतनिर्णयः, निशागतनतनिर्णयः, दशमचतुर्थलग्ननिर्णयः, भावसाधनं, ग्रहाणां भावबलतारतम्यं, दृग्बलसाधनं, स्थानबल, दिग्बल, कालबल, पक्षबल, चेष्टाबल, नैसर्गिकबलानां साधनम्, इष्टकष्टसाधनं, चेष्टाकेन्द्राणि, चेष्टारश्मयः, उच्चचेष्टाफल, चेष्टोद्दवेष्टज्ञानम्, उच्चादीनां बलप्रमाणं, सप्तवर्गबलबलस्फुटीकरणम्, आयुर्दायविचारः, तत्र अन्येषाम् आचार्याणां मतानि इत्यादयोः विषयाः प्रतिपादिताः सन्ति। धीकोटितकरणं लघुकलेवरोऽयं ग्रन्थः द्व्यधिकारात्मको अस्ति, चन्द्रग्रहणाधिकारः, सूर्यग्रहणाधिकारश्च। अर्थात् धीकोटितकरणग्रन्थे चन्द्रग्रहणाधिकारः पञ्चदश श्लोकाः, सूर्यग्रहणाधिकारे एकादश श्लोकाः सन्ति। तत्त्वप्रदीपः ग्रन्थः ग्रन्थेऽस्मिन् पञ्चाशत् श्लोकाः सन्ति। अस्योल्लेखः पद्यपञ्चाशिकारूपेणापि प्राप्यते। अस्य ग्रन्थस्य प्रतिपाद्यविषयाः एवं सन्ति: ग्रहमधिकृत्य प्रतिपादनं, ग्रहाणां स्वतन्त्रपरिचयः, ब्राह्मणादिकानां फलविचारः, विविधाः योगाः स्त्रीजातकस्य। एतेषां स्फुटीकरणमेवं वर्तते।
ग्रहाः ग्रहाणां वर्णाः अधिकारास्य ग्रहाणां विप्रादि वर्णाः दिशस्य युगानुसारं ग्रहाणां फलविचारः ग्रहाणां त्रिकोणस्थाने ग्रहाणां सौम्यत्वं च राशिस्य ग्रहाणां पुंस्त्री क्लीब तो क्लीवत्व निर्णयः दृष्टि निर्णयश्च ग्रहाणां स्वतंत्र परिचयः सूर्य परिचयः चंद्र परिचयः ग्रहाणां उच्च राशि ग्रहाणां मूल त्रिकोणानि भौम परिचयः बुध परिचयः गुरु परिचयः शुक्र परिचयः शनि परिचयः राहु परिचयः केतु परिचयश्च केतु परिचयः ग्रहाणां स्थितौ प्रशस्त भावाः च वर्णानां फलविचारः ब्राह्मणानां श्रेष्ठ फलम् ब्राह्मणानां कृते पुनर्विशिष्ट वैशिष्ट्यम् क्षत्रियाणां फलम् वैश्यानां फलम् शूद्राणां फलम् म्लेच्छानां फलम् च विविधाः योगाः सन्ति यथा राजयोगाः अन्यराजयोगाः दुर्धरायोगाः केमद्रुम् अनभासुरभाति योगाः केमद्रुम् योगाः केमद्रुम् भङ्गयोगाः सूर्ययोगाः राजयोगाः नौकायोगाः क्षत्रयोगाः प्रचुरयोगाः दग्धदर्पयोगाः नीचानां राजयोगाः पुनर्नीचानां राजयोगाः पुनर्राजयोगः मण्डलीयोगाः पुनर्राजयोगाः भूयो राजयोगाः विविधप्रकारैः वर्णिताः सन्ति एवं तत्त्वप्रदीपग्रन्थे विषयाः प्रतिपादिताः सन्ति श्रीपतिसमुच्चयः श्रीपतिसमुच्चयस्य ग्रन्थस्य उद्धरणानि विविधज्योतिषग्रन्थेषु निबन्धेषु टीकासु च दृश्यते ध्रुवमानसं करणं श्रीपतेः कालस्य ज्ञानम् अनेन ग्रन्थेन भवति उक्तञ्च अस्मिन् ग्रन्थे नत्वा श्रीपतिना विश्वसृष्टिस्थित्यन्तकारणं श्रीपतिं नूतनोपायं क्रियते ध्रुवमानसं ताको वस्वद्रिनन्दो नव सप्त अष्ट नः साङ्गः स्वाभ्यंसयुक् पृथक् अनेन ज्ञायते यद् ध्रुवमानसकरणस्य ग्रन्थस्य रचनाकालः नव सप्त अष्ट शकाब्दो वर्तते तस्माद् ग्रन्थात् सप्तदशवर्षपूर्वं धीकोटितकरणग्रन्थस्य रचना अभवत् तदनुसारं धीकोटितकरणस्य रचनाकालः नवषष्ट एकं शकाब्दं भवेदित्यु अनुमीयते ग्रन्थोऽयं पञ्चाधिकशतैः श्लोकैः युक्तोऽस्ति अस्य ग्रन्थस्य पाठविभाजनं करणग्रन्थवत् अधिकारेषु वर्तते ते एव सन्ति ध्रुवमानसकरणं मध्यमाधिकारः अस्पष्टीकरणाधिकारः पञ्चाङ्गसाधन अधिकारः त्रिप्रश्नाधिकारः चन्द्रग्रहणाधिकारः सूर्यग्रहणाधिकारः उदयास्ताधिकारः पुनश्च भूक्षेत्र इत्यधिकारः एवं ग्रन्थोऽयं नवभिरधिकारैः युक्तोऽस्ति अस्य ग्रन्थस्य उपसंहारे श्रीपते जनकस्य पितामहस्य ग्रन्थरचनास्थानस्य चोल्लेखं प्राप्यते उक्तं च भट्टकेशवपुत्रस्य
ನಾಗದೇವಸ್ಯ ನಂದನ ಶ್ರೀಪತಿ ರೋಹಿಣಿ ಖಂಡೇ ಜ್ಯೋತಿಶಾಸ್ತ್ರ ವಿದಂಬ್ಯಧಾತ್. ಅರ್ಥಾತ್ ಶ್ರೀಪತಿ ಕೇಶವ ಭಟ್ಟಸ್ಯ ಪೌತ್ರ ನಾಗದೇವ ಭಟ್ಟಸ್ಯ ಚ ಪುತ್ರ ಆಸೀತ್. ಸಹ ರೋಹಿಣಿಖಂಡ ಸಂಗಕ್ಕೆ ಸ್ಥಾನೇ ಗ್ರಂಥಂ ರಚಿತವಾನ. ಸಾರಾಂಶಿಕ ಭಟ್ಟೋತ್ಪಲ ಶ್ರೀಪತಿಶ್ಚ ಜ್ಯೋತಿಷಾಕಾಶೆ ಜ್ಯೋತಿರ್ಮಾನೋ ನಕ್ಷತ್ರ ತುಲ್ಯೋ ಸ್ತ ತೌ ಜ್ಯೋತಿಷ್ಕ್ಷೇತ್ರೇ ಜ್ಞಾನ ಪ್ರಕಾಶಂ ಪ್ರಸಾರೇತ. ಆಚಾರ್ಯ ಭಟೋತ್ಪಲ ಮೂಲಗ್ರಂಥಾನ್ ಟೀಕಾಗ್ರಂಥಾನ್ ಚ ಪ್ರಣೀತವಾನ್. ಟೀಕಾಗ್ರಂಥೇಶು ಯೋಗಯಾತ್ರಾ ಬೃಹತ್ಸಂಹಿತಾ ಬೃಹಜ್ಜಾತಕ ಲಘುಜಾತಕ ಗ್ರಂಥಾನಾಂ ವರಾಹಮಿಹಿರ್ ವಿರಚಿತಾನಾಂ ಟೀಕಾಗ್ರಂಥಾ ತೇನ ಕೃತಾ ಸಂತಿ. ಋತೇ ಚ ಸಹ ಬ್ರಹ್ಮಗುಪ್ತ ಪ್ರಣೀತಸ್ಯ ಖಂಡಖಾದ್ಯಕರಣಸ್ಯ ಪೃಥುಯಶಸಾ ಪ್ರಣೀತಸ್ಯ ಸದಪಂಚಾಶಿಕಾ ಗ್ರಂಥಸ್ಯ ಮುಂಜಾಲಕೃತ ಗ್ರಂಥಸ್ಯ ಚ ಟೀಕಾ ಗ್ರಂಥಾಃ ತೇನ ಕೃತಾಃ ಸಂತಿ. ಋತೇ ಚ ಸಹ ಬ್ರಹ್ಮಗುಪ್ತ ಪ್ರಣೀತಸ್ಯ ಖಂಡಖಾದ್ಯಕರಣಸ್ಯ ಮುಂಜಾಲಕೃತಸ್ಯ ಚ ಟೀಕಾಗ್ರಂಥಾನ ಪ್ರಣೀತವಾನ್. ತಸ್ಯ ಮೌಲಿಕ ಗ್ರಂಥಾಃ ಪ್ರಸನ್ನಜ್ಞಾನಂ ಕರ್ಣಪಾತಃ ಶಕುನಶಾಸ್ತ್ರಂ ರಮಲಸಾರಶ್ಚ ಸಂತಿ. ಕಿಂತು ತೇ ಗ್ರಂಥಾಃ ಅಧುನಾ ನ ದೃಶ್ಯಂತೆ. ಅಸ್ಯ ಗ್ರಂಥ ರಾಹುನಾಮ ಕರ್ಣಸಂಜ್ಞಕ ಅಪಿ ಕಥಿತೋಸ್ತಿ ಕಿಂತು ಅಯಮಪಿ ಗ್ರಂಥ ಅಧುನಾ ನ ಪ್ರಾಪ್ಯತೆ. ಸಂಕ್ಷೇಪೇಣ ಸಹ ತ್ರಿಷು ಸ್ಕಂಧೇಷು ಪ್ರವೀಣ ಆಸೀತ್. ಸಿದ್ಧಾಂತಪಕ್ಷಸ್ಯ ವಿದ್ವಾನ್ ಆಚಾರ್ಯ ಶ್ರೀಪತಿ ವಿವಿಧಾನ್ ಗ್ರಂಥಾನ್ ರಚಿತವಾನ್. ಸಹ ಸಿದ್ಧಾಂತಶೇಖರಸ್ಯ ಧೀಕೋಟಿತ ಕರ್ಣಸ್ಯ ರತ್ನಮಾಲಾಯಾಃ ಜಾತಕ ಪದ್ಧತಿ ಪ್ರಭೃತಿ ಗ್ರಂಥಾನಾಂ ಪ್ರಣಯನಂ ಕೃತವಾನ್. ಅಸ್ಯ ಕಾಲಃ ನವ ಷಟ್ ಶೂನ್ಯ ಸಕಾಬ್ದಮಿತ್ಯ ಅನುಮೀಯತೆ. ಆಚಾರ್ಯೋಯಂ ತ್ರಿಸ್ಕಂಧ ಜ್ಯೋತಿಷಿ ಪ್ರಾವೀಣ್ಯಂ ವಿವರತಿ. ಭವತಾಂ ಸರ್ವೇಷಾಂ ಕೃತೆ ಧನ್ಯವಾದ. ಜಯತು ಸಂಸ್ಕೃತಂ, ಜಯತು ಜ್ಯೋತಿಷಂ.